नमः। हरिः ॐ। आज्ञामन्यैरधार्याम् आज्ञामन्यैर्यधार्याम् आज्ञामन्यैरधार्याम् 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 शिरसि परिसरद् शिरसि परिसरद् शिरसि परिसरद् आज्ञामन्यैरधार्याम् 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 शिरसि परिसरद् रश्मिकोटीरकोटौ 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 आज्ञामन्यैरधार्याम् शिरसि परिसरद् रश्मिकोटीरकोटौ आज्ञामन्यैरधार्याम् शिरसि परिसरद् रश्मिकोटीरकोटौ आज्ञामन्यैरधार्याम् शिरसि परिसरद् रश्मिकोटीरकोटौ कृष्णस्याक्लिष्टकर्मा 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 दधदनुसरणात् दधदनुसरणात् कृष्णस्याक्लिष्टकर्मा दधदनुसरणात् कृष्णस्याक्लिष्टकर्मा दधदनुसरणात् कृष्णस्याक्लिष्टकर्मा दधदनुसरणात् अर्थितो देवसङ्घैः अर्थितो देवसङ्घैः अर्थितो देवसङ्घैः कृष्णस्याक्लिष्टकर्मा दधदनुसरणादर्थितो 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 देवसङ्घैः ಸರಿಯಾಗಿ ಕೇಳು. ಕೃಷ್ಣಸ್ಯಾಕ್ಲಿಷ್ಟಕರ್ಮಾ ದಧದನುಸರಣಾದರ್ಥಿತೋ ದೇವಸಂಘೈಃ कृष्णस्याक्लिष्टकर्मा दधदनुसरणादर्थितो देवसङ्घैः सङ्घैः कृष्णस्याक्लिष्टकर्मा कृष्णस्याक्लिष्टकर्मा दधदनुसरणादर्थितो देवसङ्घैः ಭೂಮಾವಾಗತ್ಯ ಭೂಮನ್ ಅಸುಕರಮಕರೋಃ ಭೂಮಾವಾಗತ್ಯ ಭೂಮನ್ ಅಸುಕರಮಕರೋಃ भूमावागत्य भूमन्नसुकरमकरोः भूमावागत्य भूमन्नसुकरमकरोः ಬ್ರಹ್ಮಸೂತ್ರಸ್ಯ ಭಾಷ್ಯಂ ब्रह्मसूत्रस्य भाष्यं ಭೂಮಾವಾಗತ್ಯ ಭೂಮನ್ನಸುಕರಮಕರೋರ್ಬ್ರಹ್ಮಸೂತ್ರಸ್ಯ ಭಾಷ್ಯಂ
भूमावागत्य भूमन्नसुकरमकरोर्ब्रह्मसूत्रस्य भाष्यम् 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 दुर्भाष्यं यस्य दस्योः दुर्भाष्यं यस्य दस्योः मणिमत मणिमत उदितं दुर्भाष्यं यस्य दस्योः मणिमत उदितं दुर्भाष्यं यस्य दस्योर्मणिमत उदितं वेदसद्युक्तिभिस्त्वं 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 दुर्भाष्यं यस्य दस्योर्मणिमत उदितं वेदसद्युक्तिभिस्त्वम् ಆಜ್ಞಾ ಒಂದು ಲೈನ್ ಪೂರ್ತಿ ಹೇಳ್ತೀನಿ ಶ್ಲೋಕ ನೀಟಾಗಿ ಕಾಂಟ್ರಾಕ್ಟ್ ತಿಳಿಸ್ಕೊಟ್ಟು ಹೇಳು. ಆಜ್ಞಾಮನ್ಯೈರಧಾರ್ಯಾಂ ಶಿರಸಿ ಪರಿಸರದ್ರಶ್ಮಿಕೋಟೀರಕೋಟೌ ಕೃಷ್ಣಸ್ಯಾಕ್ಲಿಷ್ಟಕರ್ಮಾದಧದನುಸರಣಾದರ್ಥಿತೋ ದೇವಸಂಘೈಃ ಭೂಮಾವಾಗತ್ಯ ಭೂಮನ್ನಸುಕರಮಕರೋರ್ಬ್ರಹ್ಮಸೂತ್ರಸ್ಯ ಭಾಷ್ಯಂ ದುರ್ಭಾಷ್ಯಂ ಯಸ್ಯ ದಸ್ಯೋರ್ಮಣಿಮತ ಉದಿತಂ ವೇದಸದ್ಯುಕ್ತಿಭಿಸ್ತ್ವಂ आज्ञामन्यैरधार्यां शिरसि परिसरद्रश्मिकोटिरकोटौ कृष्णस्याक्लिष्टकर्मा दधदरुशरणादर्थितो देवसङ्घैः भूमावागत्य भूमन्नसुकरमकरोर्ब्रह्मसूत्रस्य भाष्यम् दुर्भाष्यं यस्य दस्योर्मणिमत उदितं वेदसद्युक्तिभिस्त्वम् आज्ञामन्यैरधार्यां शिरसि परिसरद्रश्मिकोटिरकोटौ कृष्णस्याक्लिष्टकर्मा दधदनुसरणादर्थितो देवसङ्घैः भूमावागत्य भूमन्नसुकरमकरोर्ब्रह्मसूत्रस्य भाष्यम् दुर्भाष्यं यस्य दस्योर्मणिमत उदितं वेदसद्युक्तिभिस्त्वम् శ్రీకృష్ణార్పణమస్తు.